श्री महालक्ष्मी अष्टकम् नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोस्तुते नमस्ते गरुडारूढे कोलासुरभयङ्करि सर्वपापहरे देवि महालक्ष्मी नमोस्तुते सर्वज्ञे सर्ववरदे सर्व सर्व दुष्ट हरे देवी, महालक्ष्मी नमोस्तुते सिद्धि बुद्धि सिद्धिबुद्धि प्रदेदे मुक्ति प्रदायिनी, मंत्रमूर्ते सदा देवी, महालक्ष्मी नमोस्तुते, रहिते देवी, नमोस्त शक्ति महेश्वरी योगजे योग संभूते महालक्ष्मीनमोस्तुते स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मी नमोस्तुते पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्माता महालक्ष्मी नमोस्तुते श्वेताम्बरधरे देवी నాంకారూషితే జగత్స్థితే నమోస్తుతే ఫలశ్రుతి స్తోత్రం మహాలక్ష్మ్యాష్టకస్తోత్రం యేద్భక్తిమార సర్వసిద్ధిమవాప్నోతి రాజ్యం ప్రాప్నోతి సర్వదా ఏకకాలే పఠే నిత్యం మహాపాప వినాశనం द्विकालं यः पठेन्नित्यं धनधान्यसमन्वितः त्रिकालं यः पठेन्नित्यं महाशत्रुविनाशेन महालक्ष्मीर्भवेन्नित्यं प्रसन्नवरदासुभा महालक्ष्मी नमोऽस्तु ते इति इन्द्रकृतं महालक्ष्म्याष्टकं सम्पूर्णम्